श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तरगतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये कंसवधो नाम त्रयोदशोऽध्यायः। गर्गशूरसुतोक्त्या व्रजमायात् सात्वतां पुरोधाः सह चक्रे क्षत्रिययोग्यान् संस्कारान् कृष्णरोहिणीसून्वोः। ऊचे नन्दसुतोऽयं तव विष्णोर्नावमो गुणैः सर्वैः। सर्वे चैतत्राताः सुखमाप्स्यन्त्युन्नतं भवत्पूर्वाः। इत्युक्तः स मुमोदप्रययौ गर्गोऽपि केशवोऽथाद्यः। स्वपदैरग्रजयुक्तश्चक्रे पुण्यं व्रजन् व्रजोद्देशम्। स कदाचिच्छिशुभावं कुर्वन्त्या मातुरात्मनो भूयः। अपनेतुं परमेशो मृदं जघासे क्षतां वयस्यानाम्। मात्रोपालब्ध ईशो मुखविरतिमकर्णाम्बमृद्भक्षिताहम्। पश्येत्यास्यान्तरे तु प्रकृतिविकृतियुक्सा जगत्पर्यपश्यत्। इत्थं देवोऽप्यचिन्त्यामपरदुरधिगां शक्तिमुच्चां प्रदर्श्य प्रायो ज्ञातात्मतत्त्वां पुनरपि भगवानावृणोदात्मशक्त्या। इति प्रभुः सलीलया हरिर्जगद्विडम्बयन् चचारगोष्ठमण्डलेऽप्यनन्तसौख्यचिद्घनः। कदाचिदीश्वरस्तनं पिबन् यशोदयापयः सृतन्निधातुमुज्झितो बभञ्जदध्यमत्रकम्। प्रमथ्यमानदध्युरुप्रजातमिन्दुसन्निभम् नवं हि नीतमाददेरहो जघासचेशिता। प्रजायते हि यत्कुले यथा युगं यथा वयः तथा प्रवर्तनं भवेद्दिवौकसां समुद्भवे। इति स्वधर्ममुत्तमं दिवौकसां प्रदर्शयन् अधर्मपावकोऽपि सन् विडम्बते जनार्दनः। नृतिर्यगादिरूपकः स बाल्ययौवनादियुक् क्रियाश्च तत्तदुद्भुवाः करोति शाश्वतोऽपि सन्। स विप्रराजगोपकः स्वरूपकस्तदुद्भवाः तदा तदा विचेष्टते क्रियाः सुरान् विशिक्षयन्। तथाप्यनन्यदेवता समन्निजं बलं प्रभुः प्रकाशयन् पुनः पुनः प्रकाशयत्यजो गुणान्। अथात्तयष्टिमीक्ष्यतां स्वमातरं जगद्गुरुः स पुप्लुवे तमन्वयान्मनोविदूरमङ्गना। पुनः समीक्ष्य तच्छ्रमं जगाम तत्करग्रहम् प्रभुः स्वभक्तवश्यतां प्रकाशयन्नुरुक्रमः। सदा विमुक्तमीश्वरं निबद्धुमञ्जसा ददे यदैव दाम गोपिका न तत्पुपूरतं प्रति। समस्तदामसञ्चयः सुसन्धितोऽप्यपूर्णतां ययावनन्तविग्रहे शिशुत्वसम्प्रदर्शके। अबन्धयोग्यतां प्रभुः प्रदर्श्य लीलया पुनः स एकवत्सपाशकान्तरं गतोऽखिलं भरः। सुतस्य मातृवश्यतां प्रदर्श्य धर्ममीश्वरः बभञ्जतौ दिवि स्पृशौ यमार्जुनौ सुरात्मजौ। तयावरोप्यवध्यता चतुर्षु च प्रयोजितः अनन्तरं तृणोद्भ्रमिस्तपोचरद्वरं च तम्। अवापते त्रयो हता शिशुस्वरूपविष्णुना धुनिश्च मुश्च तौ तरु समाश्रितौ निषूदितौ। तरुप्रभङ्गतो मुना तरु च शापसम्भवौ। पुरा हि नारदान्तिके दिगम्बरौ शशापसः। धनेशपुत्रकौ द्रुतं तरुत्वमाप्नुतन्त्विति ततो हि तौ निजान्तनुं हरेः प्रसादतः शुभौ। अवापतु स्तुतिं प्रभोर्विधाय जग्मतुर्गृहम् नलकूबरमणिग्रीवौ मोचयित्वा तु शापतः। वासुदेवोऽथ गोपालैर्विस्मितैरभिवीक्षितः वृन्दावनं ययासुः सनन्दसूनुर्बृहद्वने। ससर्जरो मकूपेभ्यो वृकान् व्याघ्रसमान् बले।
अनेककोटिसङ्घैस्तैः पीड्यमाना व्रजालयाः ययुर्वृन्दावनन्नित्यानन्दमादाय नन्दजम् इन्दिरापतिरानन्दपूर्णो वृन्दावने प्रभुः नन्दयामास नन्दादीनुद्दामतरचेष्टितैः स चन्द्रतो हसत्कान्तवदनेनेन्दुवर्चसा संयुतो रौहिणे येन वत्सपालो बभूवः दैत्यं स वत्सतनुमप्रमयः प्रगृह्य कंसानुगं हरवरादपरैरवध्यम् प्रक्षिप्य वृक्षशिरसिन्यहनद्बकोऽपि कंसानुगोऽथ विभुमच्युतमाससाद स्कन्दप्रसादकवचः समुखे चकार गोविन्दमग्निवदमुं प्रदहन्तमुच्चैः चच्छर्दतुण्डशिरसैव निहन्तुमेनमायान्तमीक्ष्य जगृहेस्य स तुड्डमीशः तुण्डद्वयं यदुपतिः करपल्लवाभ्यां सङ्गृह्य चाशु विददार च पक्षिदैत्यम् ब्रह्मादिभिः कुसुमवर्षिभिरीड्यमानः सायं ययौ व्रजभुवं सहितोऽग्रजेन एवं सदेववरवन्दितपादपद्मो गोपालकेषु विहरन् भुवि षष्ठमब्दम् प्राप्तो गवामखिलपोऽपि स पालको भूद्वृन्दावनान्तरगसान्द्रलताविताने ज्येष्ठं विहाय स कदाचिदचिन्त्यशक्तिर्गोगोपगोगणयुतो यमुनातटेषु रेमे भविष्यदनुवीक्ष्य हि गोपदुःखं तद्बोधनाय निजमग्रजमेषु सोधात् तं ब्रह्मणो वरबलादुरगन्त्ववध्यं सर्वैरवार्यविषवीर्यमृते सुपर्णात् विज्ञाय तद्विषविदूषितवारिपानसन्नान् पशूनपि वयस्य जनान् स आवीत् तद्दृष्टिदिव्यसुधया सहसाभिवृष्टाः सर्वेऽपि जीवितमवापुरथोच्चशाखम् कृष्णः कदम्बमधिरुह्य ततोऽतितुङ्गादास्फोट्यगाढरशनोऽन्यपतद्विषोदे सार्पह्रदः पुरुषसारनिपातवेगसङ्ख्योभितो रगविषोच्छ्वसिताम्बुराशिः पर्यक्प्लुतो विषकषाय विभीषणोर्मि भीमो धनुःशतमनन्तबलस्य किन्तत् तं यामुनह्रदविलोलकमाप्यनागः काल्यो निजैः समदशत्सह वासुदेवम् भोगैर्बबन्ध च निजेश्वरमेनमग्न्यः सेहे तमीश उत भक्तिमतोपराधम् उत्पातमीक्ष्य तु तदाखिलगोपसङ्घस्तत्राजगामहलिना प्रतिबोधितोऽपि दृष्ट्वा निजाश्रयजनस्य बहो सुदुःखं कृष्णस्वभक्तमपि नागममुम् अमर्द तस्योन्नतेषु सफणेषु ननर्तकृष्णो ब्रह्मादिभिः कुसुमवर्षिभिरीड्यमानः आर्तो मुखैरुरुवमन् रुधिरं स नागो नारायणं तमरणं मनसा जगाम तच्चित्रताण्डवविरुग्णफणातपत्रं रक्तं वमन्तमुरुसन्नधियन्नितान्तम् दृष्ट्वा हि राजमुपसेदुरमुष्यपत्न्यो नेमुश्च सर्वजगदादिगुरुं भुवीशम् ताभिस्तुतः स भगवानमुना च तस्मै दत्त्वा भयं यमसहोदरवारितोमुम् उत्सृज्य निर्विषजलां यमुनाञ्चकार संस्तूयमानचरितः सुरसिद्धसाध्यैः गोपैर्बलादिभिरुदीर्णतरप्रमोदैः सार्धं समेत्य भगवानरविन्दनेत्रः तां रात्रिमत्र निवसन् यमुनातटे सदा वाग्निमुद्धतबलं च पपौ व्रजार्थे इत्थं सुरासुरगणैरविचिन्त्य दिव्यकर्माणि गोकुलगते गणितोरुशक्तौ कुर्वत्यजे व्रजभुवामभवद्विनाश उग्राभिधादसुरतस्तरुरूपतोलम् तद्गन्धतो नृपशु मुख्यसमस्तभूतान्यापुर्मृतिं बहुलरोगनिपीडितानि धातुर्वराज्जगदभावकृतैकबुद्धिर्वध्यो न केनचिदसौ तरुरूपदैत्यः सङ्कर्षणेऽपि तदुदारविषानुविष्टे कृष्णो निजस्पर्शतस्तमपेतरोगम् कृत्वा बभञ्जविषवृक्षममुं बलेन तस्यानुगैः सह तदा कृतिभिः समस्तैः दैत्यांश्च गोवपुष आत्तवरान् विरिञ्चात् मृत्यूज्झितानपि निपात्य ददाह वृक्षान्
विक्रीड्य रामसहितो यमुनाजले स नीरोगमाशु कृतवान् व्रजमब्जनाभः सप्तोक्षणोऽतिबलवीर्ययुता नदम्यान् सर्वैर्गिरीशवरतो दितिजप्रधानान् हत्वा सुतामलभदाशु विभुर्यशोदा भ्रातुः स कुम्भकसमाह्वयिनोऽपि नीलाम् या पूर्वजन्मनि तपः प्रथमैव भार्या भूयासमित्यचरदस्य हि सङ्गमो मे स्यात्कृष्णजन्मनि समस्तवराङ्गनाभ्यः पूर्वन्त्विति स्म तदिमां प्रथमं स आप अग्रे द्विजत्वत उपावहदेशनीलाङ्गोपाङ्गना अपि पुरा वरमापिरेयत् संस्कारतः प्रथममेव सुसङ्गमो नो भूयात्तवेति परमाप्सरसः पुरायाः तत्राथ कृष्णमवदन् सबलं वयस्याः पक्वानि तालसुफलान्यनुभोजयेति इत्यर्थितः सबल आपसतालवृन्दन् गोपैर्दुरासदमतीव हि धेनुकेन विघ्नेशतो वरमवाप्य सुदुष्टदैत्यो दीर्घायुरुत्तमबलः कदनप्रियोऽभूत् नित्योद्धतः स उतराममवेक्ष्य तालवृन्दात् फलानि गलयन्तमथाभ्यधावत् प्रापुः खरस्वरतराः खरराक्षसारिं कृष्णं बलेन सहितं निहताश्च तेन सर्वान् निहत्य खररूपधरान् स दैत्यान् विघ्नेश्वरस्य वरतोऽन्यजनैरवध्यान् पक्वानि तालसुफलानि निजेषु चादाद्दुर्वारपौरुषगुणोद्भरितो रमेशः पक्षद्वयेन विहरत्स्वथ गोपकेषु दैत्यः प्रलम्ब इति कंसविसृष्ट आगात् कृष्णस्य पक्षिषु जयत्स्वथ राममेत्यपापः पराजित उवाहतमुग्ररूपः भीतेन रोहिणीसुतेन हरिस्तुतोऽसौ स्वाविष्टतामुपदिदेशबलाभिपूर्त्यै तेनैव पूरितबलोऽम्बरचारिणं तं पापं प्रलम्भमुरुमुष्टिहतं चकार तस्मिन् हते सुरगणा बलदेव नाम रामस्य चक्रुरतितृप्तियुता हरिश्च वह्निं पपौ पुनरपि प्रदहन्तमुच्चैर्गोपांश्च गोगणमगण्यगुणार्णवोपात् कृष्णं कदाचिदतिदूरगतं वयस्या ऊचुः क्षुधर्दिततरा वयमित्युदारम् सोऽप्याह सत्रमिह विप्रगणाश्चरन्ति तान् याचतेति परिपूर्णसमस्तकामः तान् प्राप्य काममनवाप्य पुनश्च गोपाः कृष्णं समीयुरथ तानवदत्स देवः पत्नीः समर्थयतमद्वचनादिति स्म चक्रुश्च ते तदपिता भगवन्तमापुः ताः षडिवधान्न परिपूर्णकराः समेताः प्राप्ता विसृज्य पतिपुत्रसमस्तबन्धून् आत्मार्चनैकपरमा विससर्ज कृष्ण एका पतिप्रविधृता पदमापविष्णोः भुक्त्वाथ गोपसहितो भगवांस्तदन्नं रेमे च गोकुलमवाप्य समस्तनाथः आज्ञातिलङ्घनकृते स्वकृतापराधात् पश्चात् सुतप्तमनसोऽप्यभवन् स्म विप्राः कृष्णोऽथ वीक्ष्य पुरुहूतमः प्रयत्नं गोपान्यवारयदविस्मरणाय तस्य मामानुषोऽयमिति मामवगच्छतात् स इत्यव्ययोऽस्य विदधे महभङ्गमीशः गोपांश्च तान् गिरिमहोस्मदुरुस्वधर्म इत्युक्तिसच्छलत आत्ममहेवतार्य भूत्वातिविस्तृतनुर्बुभुजे बलिं सनानाविधान्नरसपानगुणैः सहैव इन्द्रोऽथ विस्मृतरथाङ्गधरावतारो मेघान् समादिशदुरूदकपूगवृष्ट्यै ते प्रेरिताः सकलगोकुलनाशनाय धाराविते रुरुनागकरप्रकाराः ताभिर्निपीडितमुदीक्ष्य सकञ्जनाभः सर्वं व्रजं गिरिवरं प्रसभं दधार वामेन कञ्जदलकोमलपाणिनैव तत्राखिलाः प्रविविशुः पशुपाः सगोभिः वृष्ट्वोरुवार्यथ निरन्तरसप्तरात्रन्त्रातन्निरीक्ष्य हरिणा व्रजमश्रमेण शक्रोऽनुसंस्मृतसुरप्रवरावतारः पादाम्बुजं यदुपतेः शरणं जगाम तुष्टावचैनमुरुवेदशिरोगताभिर्गीर्भिः सदा गणितपूर्णगुणार्णवन्तम्
गोभृद्गुरुं हरगुरोरपि गोगणेन युक्तः सहस्रगुरगाधगुमग्र्यमग्र्यात् त्वत्तो जगत्सकलमाविरभूदगण्यधाम्नस्त्वमेव परिपासि समस्तमन्ते अच्छि त्वयैव जगतोऽस्य हि बन्धमोक्षौ न त्वत्समोऽस्ति कुहचित् परिपूर्णशक्ते क्षन्तव्यमेव भवता मम बाल्यमीश त्वत्संश्रयोऽस्मि हि सदेत्यभिवन्दितोऽजः क्षान्तं सदैव भवतस्तव शिक्षणाय पूजापहारविधिरित्यवदद्रमेशः गोविन्दमेनमभिषिच्य स गोगणेशो गोभिर्जगामगुणपूर्णमुं प्रणम्य गोपैर्गिरां पतिरपि प्रणतोऽभिगम्य गोवर्धनोद्धरणसङ्गतसंशयैः सह कृष्णं ततः प्रभृति गोपगणा व्यजानन्नारायणोऽयमिति गर्गवचश्च नन्दात् नारायणस्य सम इत्युदितं निशम्य पूजाञ्च चक्रुरधिकामरविन्दनेत्रे स्कन्दादुपात्तवरतो मरणादपेतं दृष्ट्वा च रामनिहतं बलिनं प्रलम्बम् चक्रुर्विनिश्चयममुष्यसुराधिकत्वे गोपा अथास्य विदधुः परमाञ्च पूजाम् कात्यायनीव्रतधरा स्वपतित्वहेतोः कन्या उवाह भगवानपराश्च गोपीः अन्यैर्धृता अयुगबाणशराभिनुन्नाः प्राप्ता निशास्वरमयच्छशिराजितासु तास्वत्र तेन जनिता दशलक्षपुत्रा नारायणाह्वययुता बलिनश्च गोपाः सर्वेऽपि दैवतगणा भगवत्सुतत्वमाप्तुं धरातलगता हरिभक्तिहेतोः तास्तत्र पूर्ववरदानकृते रमेशो रामाद्विजत्वगमनादपि पूर्वमेव सर्वानिशास्वरमयत्समभीष्टसिद्धिचिन्तामणिर्हि भगवानशुभैरलिप्तः सम्पूर्णचन्द्रकरराजितसद्रजन्यां वृन्दावने कुमुदकुन्दसुगन्धवाते श्रुत्वा मुकुन्दमुखनिःसृतगीतसारङ्गोपाङ्गना मुमुहुरत्र ससार यक्षः रुद्रप्रसादकृतरक्ष उतास्य सख्युर्भृत्यो बली खरतरोऽपि च शङ्खचूडः ताः कालयन् भगवतस्तलताडनेन मृत्युञ्जगाममणिमस्य जहार कृष्णः नाम्नाप्यरिष्ट उरुगाय विलोमचेष्टो गोष्ठं जगामवृषभाकृतिरप्यवध्यः शम्भोर्वरादनुगतश्च सदैवकं सङ्गाभीषयन्तममुमाह्वयदाशु कृष्णः सोऽप्याससाद हरिमुग्रविषाणकोटिमग्रे निधाय जगृहेस्य विषाणमीशः भूमौ निपात्य च वृषासुरमुग्रवीर्यं यज्ञे यथा पशुममारयदग्र्यशक्तिः केशीतुकं सविहितस्तुरगस्वरूपो गिर्यात्मजा वरमवाप्य सदा विमृत्युः पापः स केशवमवापमुखेस्य बाहुं प्रावेशयत्स भगवान् ववृधेस्य देहे तत्खादनाय कुमतिः सकृतप्रयासः शीर्णास्य दन्तदशनच्छदरुद्धवायुः दीर्णः पपात च मृतो हरिरप्यशेषैर्ब्रह्मेश शक्रदिनकृत्प्रमुखैस्तुतोऽभूत् व्योमश्च नाममयसूनुरजप्रसादाल्लब्धामितायुरखिलान् विदधे बिलेसः तं श्रीपतिः सुरपतिः पशुवद्विषस्य निस्सारितान् बिलमुखादखिलांश्चकार कुर्वत्यनन्यविषयाणि दुरन्तशक्तौ कर्माणि गोकुलगतेऽखिललोकनाथे कंसाय सर्ववदत्सुरकार्यहेतोर्ब्रह्माङ्कजो मुनिरकारि यदीशपित्रा श्रुत्वातिकोपरभसोच्चलितः स कंसो बद्ध्वा स भार्यमथ शूरजमुग्रकर्मा अक्रूरमाश्वदिशदानयनाय विष्णो रामान्वितस्य सह गोपगणैरथेन संसेवनाय स हरेरभवत्पुरैव नाम्ना किशोर इति यः सुरगायकोऽभूत् स्वायम्भुवस्य च मनोः परमांशयुक्त आवेशयुक्कमलजस्य बभूव विद्वान् सोऽक्रूर इत्यभवदुत्तमपूज्यकर्मा वृष्णिष्वथासस हि भोजपतेश्च मन्त्री आदिष्ट एव जगदीश्वरदृष्टिहेतोरानन्दपूर्णसुमना अभवत्कृतार्थः
आरुह्य तद्रथवरं भगवत्पदाब्जमब्जोद्भवप्रणतमन्तरमन्तरेण सञ्चिन्तयन् पथि जगाम स गोष्ठमाराद्दृष्ट्वा पदायितभुवं मुमुदे परस्य सोचेष्टतात्र जगदीशितुरङ्गसङ्गाल्लब्धोच्चयेन निखिलाघविदारणेषु पांसुष्वजेशपुरुहूतमुखोच्च विद्युद्भ्राजत्किरीटमणिलोचनगोचरेषु सोपश्यताथ जगदेकगुरुं समेतमग्रोद्भवेन भुवि गा अपि दोहयन्तम् आनन्दसान्द्रतनुमक्षयमेन मीक्ष्य हृष्टः पपातपदयोः पुरुषोत्तमस्य उत्थाप्यतं यदुपतिः स बलो गृहं स्वन्नीत्वोपचारमखिलं प्रविधाय तस्मिन् नित्योदिताक्षयचिदप्यखिलं स तस्माच्छुश्रावलोकचरितानुविडम्बनेन श्रुत्वा सकं सहृदि संस्थितमब्जनाभः प्रातस्तु गोपसहितो रथमारुरोह रामश्वफल्कतनयाभियुतो जगामयानेन तेन यमुना तटमव्ययात्मा संस्थाप्यतौ रथवरे जगताभिवन्द्यौ श्वाफल्किराश्ववततारयमस्वसारम् स्नात्वा स तत्र विधिनैव कृताघमर्षशेषासनं परमपूरुषमत्र चैक्षत् नित्यं हि शेषमभिपश्यति सिद्धमन्त्रो दानेश्वरः स तु तदा ददृशे हरिञ्च अग्रे हि बालतनुमत्र समीक्ष्य कृष्णं किन्नास्ति यान इति यानमुखो बभूव तत्रापि कृष्णमभिवीक्ष्य पुनर्निमज्य शेषोरुभोगशयनं परमं ददर्श ब्रह्मेश शक्रमुखदेवमुनीन्द्रवृन्दसंवन्दिता निघ्रयुगमिन्दिरया समेतम् स्तुत्वा वरस्तुतिभिरव्ययमब्जनाभं सोऽन्तर्हिते भगवति स्वकमारुरोह यानञ्च तेन सहितो भगवान् जगाम सायं पुरीं सह बलो मधुरामनन्तः अग्रेऽथ दानपतिमक्षयपौरुषो सावीशो विसृज्य सबलः सहितो वयस्यैः द्रष्टुं पुरीमभिजगाम नरेन्द्रमार्गे पौरैः कुतूहलयुतैरभिपूज्यमानः आसाद्य कुञ्जरगतं रजकं ययाचे वस्त्राणि कंसदयितं गिरिजावरेण मृत्युज्झितं सपदि तेन दुरुक्तिविद्धः पापं कराग्रमृदितं व्यनयद्यमाय हत्वा तमक्षतबलो भगवान् प्रगृह्य वस्त्राणि चात्मसमितानि बलस्य चादात् दत्त्वा पराणि सखिगोपजनस्य शिष्टान्यास्तीर्य तत्र च पदं प्रणिधाय चागात् ग्राह्यापहेयरहितैकचिदात्मसान्द्रस्वानन्दपूर्णवपुरप्ययशोषहीनः लोकान् विडम्ब्य नरवत्समलक्तकाद्यैर्वप्त्रा विभूषित इवाभवदप्रमेयः मालामवाप्य च सुदामत आत्मतन्त्रस्तावक्षयोनुजगृहे निजपार्षदौ हि पूर्वं विकुण्ठसदनाद्धरिसेवनाय प्राप्तौ भुवं मृजनपुष्पकरौ पुरापि सर्वेष्टपुष्टिमिह तत्र सरूपताञ्च कृष्णस्तयोर्वरमदादथ राजमार्गे गच्छन् ददर्श वनितान्नरदेवयोग्यमादाय गन्धमधिकं कुटिलां व्रजन्तीम् तेनार्थिता सपदि गन्धमदात्रिवक्रा तेनाग्रजेन सहितो भगवान् लिलिम्पे ताञ्चाश्वृजुत्वमनयत् स तयार्थितोऽलमायामि कालत इति प्रहसन्नमुञ्चत् पूर्णेन्दुवृन्दनिवहाधिककान्तिकान्तसूर्यामितोरुपरमद्युतिसौख्यदेहः पीताम्बरः कनकभासुरगन्धमाल्यः शृङ्गारवारिधिरगण्यगुणार्णवोगात् प्राप्याथ चायुधगृहं धनुरेश दत्तं कृष्णः प्रसह्य जगृहे सकलैरभेद्यम् कांसं स नित्यपरिपूर्णसमस्तशक्तिरारोप्य चैनमनुकृष्य बभञ्ज मध्ये तस्मिन् सुरासुरगणैरखिलैरभेद्ये भग्ने बभूव जगदण्डविभेदभीमः शब्दः स येन निपपात भुवि प्रभग्नसारोऽसुरोद्धृतियुतोऽपि तदैव कंसः आदिष्टमप्युरुबलं भगवान् स तेन सर्वं निहत्य सबलः प्रययौ पुनश्च
नन्दादिगोपसमितिं हरिरत्र रात्रौ भुक्त्वा पयोन्वितशुभान्नमुवास कामम् कंसोऽप्यतीव भयकम्पितहृत्सरोजः प्रातर्नरेन्द्रगणमध्यगतोऽधिकोच्चम् मञ्चं विवेश सह जानपदैश्च पौरैर्नानानुमञ्चकगतैर्युवती समेतैः संस्थाप्य नागमुरुरङ्गमुखे कुवल्या पीडङ्गिरीन्द्रसदृशं करिसादियुक्तम् चाणूरमुष्टिकमुखानपि मल्लवीरान् रङ्गे निधाय हरिसंयमनङ्किलैच्छत् अक्षौहिणी गणितमस्य बलञ्च विंशदासीदसह्यमुरुवीर्यमनन्यवध्यम् शम्भोर्वरादपि च तस्य सुनीथनामा यः पूर्वमासवृक इत्यसुरोऽनुजोऽभूत् सप्तानुजा अपि हि तस्य पुरातना ये सर्वेऽपि कंसपृतना सहिताः स्मरङ्गे तस्थुः स राममभियान्तमुदीक्ष्य कृष्णमात्तायुधायुधि विजेतुमजं सुपापाः कृष्णोऽपि सूर्य उदिते सबलो वयस्यैः सार्धं जगाम वररङ्गमुखं सुरेशैः संस्तूयमान उरुविक्रम आसुराणान्निर्मूलनाय सकलाचरितोरुशक्तिः आयन् जगद्गुरुतमो बलिनं गजेन्द्रं रुद्रप्रसादपरिरक्षितमाश्वपश्यत् दुष्टोरुरङ्गमुखसंस्थितमीक्ष्य चैभ्यं पापापयाहि न चिरादिति वाचमूचे क्षिप्तः स ईश्वरतमेन गिरीशलब्धाद्दृप्तो वराज्जगति सर्वजनैरवध्यः नागन्त्ववध्यमभियापयते ततोऽग्रे पापो दुरन्तमहिमं प्रतिवासुदेवम् विक्रीड्यतेन करिणा भगवान् स किञ्चिद्धस्ते प्रगृह्य विनिकृष्य निपात्य भूमौ कुम्भे पदं प्रतिनिधाय विषाणयुग्ममुत्कृष्य हस्तिपमहन्निपपातसोऽपि नागं ससादिनमवध्यमसौ निहत्य स्कन्धे विषाणमवसृज्य सहाग्रजेन नागेन्द्रसान्द्रमदबिन्दुभिरञ्चिताङ्गः पूर्णात्मशक्तिरमलः प्रविवेशरङ्गम् विष्टे जगद्गुरुतमे बलवीर्यमूर्तौ रङ्गं मुमोद च शुशोषजनोऽखिलोऽत्र कञ्जं तथापि कुमुदं च यथैव सूर्य उद्यत्यजेऽनुभविनो विपरीतकाश्च रङ्गं प्रविष्टमभिवीक्ष्य जगादमल्लः कंसप्रियार्थमभिभाष्य जगन्निवासम् चाणूर इत्यभिहितो जगतामवध्यः शम्भुप्रसादत इदं शृणु माधवेति राजैव दैवदमिति प्रवदन्ति विप्राराज्ञः प्रियं कृतवतः परमा हि सिद्धिः योत्स्यावतेन नृपतिप्रियकाम्यया वां रामोऽभियुध्यतु बली सह मुष्टिकेन इत्युक्त आह भगवान् परिहासपूर्वमेवं भवत्विति स तेन तदाभियातः सन्दर्श्य दैवतपतिर्युधिमल्ललीलां मौहूर्तिकीमथ पदोर्जगृहे स्वशत्रुम् उत्क्षिप्यतङ्गगनगं गिरिसन्निकाशमुद्भ्राम्य चाथ शतशः कुलिशाक्षताङ्गम् आविध्य दुर्धरबलो भुवि निष्पिपेशचूर्णीकृतः स निपपात यथा गिरीन्द्रः कृष्णं च तुष्टुरथो दिवि देवसङ्घामर्त्या भुवि प्रवरमुत्तमपूरुषाणाम् तद्वद्बलस्य दृढमुष्टिनिपिष्टमूर्धा भ्रष्टस्तदैव निपपात स मुष्टिकोऽपि कूटश्च कोसल उतच्छलनामधेयो द्वौ तत्र कृष्णनिहतावपरो बलेन कंसस्य ये त्ववरजाश्च सुनीथमुख्याः सर्वे बलेन निहताः परिघेण वीराः ताभ्यां हतानभिसमीक्ष्य निजान् समस्तान् कंसोदिदेशबलमक्षयमुग्रवीर्यम् रुद्रप्रसादकृतरक्षमवध्यमेतौ निस्सार्य दण्डमधिकं कुरुतेति पापः श्रुत्वैव राजवचनं बलमक्षयन् तदक्षौहिणी दशकयुग्ममनन्तवीर्यम् कृष्णं चकार विविधास्त्रधरं स्वकोष्ठे सिंहं यथा किल सृगालबलं समेतम् जानन्नपीश्वरमनन्तबलं महेन्द्रः कृष्णं रथं निजमयात यदायुधाढ्यम् शुश्रूषणाय परमस्य यथा समुद्रमर्घ्येण पूरयति पूर्णजलञ्जनोऽयम्
स्वंस्यन्दनन्तु भगवान् स महेन्द्रदत्तमारुह्य सूतवरमातलिसङ्गृहीतम् नानायुधोग्रकिरणस्तरणिर्यथैव ध्वान्तं व्यनाशयदशेषत आशु सैन्यम् निःशेषतो विनिहते स्वबले स कंसश्चर्मासि पाणिरभियातुमियेष कृष्णम् तावत्तमेव भगवन्तमभिप्रयान्तमुत्तुङ्गमञ्च शिरसि प्रददर्श वीरम् तं श्येन वेगमभितः प्रतिसञ्चरन्तन्निश्छिद्रमाशु जगृहे भगवान् प्रगृह्य केशेषु चैनमभिमृश्य करेण वामेनोद्धृत्य दक्षिणकरेण जघानकेस्य सञ्चालितेन मुकुटेन विकुण्डलेन कर्णद्वयेन विगताभरणोरसा च स्रस्ताम्बरेण जघनेन सुशोच्यरूपः कंसो बभूव नरसिंहकराग्रसंस्थः कृष्यतं सुरपतिः परमोच्चमञ्चादन्यैरजेयमतिवीर्यबलोपपन्नम् अब्जोद्भवेशवरगुप्तमनन्तशक्तिर्भूमौ निपात्य स ददौ पदयोः प्रहारम् देहे तु यो भवदमुष्य रमेशबन्धुर्वायुः स कृष्णतनुमाश्रयदन्यपापम् दैत्यञ्चकर्ष हरिरत्र शरीरसंस्थं पश्यत्सु कञ्जजमुखेषु सुरेष्वनन्तः द्वेषात् स सर्वजगदेकगुरो स्वकीयैः पूर्वं प्रमापितजनैः सहितः समस्तैः धात्र्यादिभिः प्रतिययौ कुमतिस्तमोऽन्धमन्येऽपि चैवमुपयान्ति हरावभक्ताः नित्यातिदुःखमनिवृत्तिसुखव्यपेतमन्धं तमो नियतमेति हरावभक्तः भक्तोऽपि कञ्जजगिरीशमुखेषु सर्वधर्मार्णवोऽपि निखिलागमनिर्णयेन यो वेत्ति निश्चितमतिर्हरिमब्जजेष पूर्वाखिलस्य जगतः सकलेऽपि काले सृष्टिस्थितिप्रलयमोक्षदमात्मतन्त्रं लक्ष्म्या अपीशमतिभक्तियुतः समुच्येत् तस्मादनन्तगुणपूर्णममुं रमेशन्निश्चित्य दोषरहितं परयैव भक्त्या विज्ञाय देवतगणाश्च यथाक्रमेण भक्त्या हरेरिति सदैव भजेत धीरः निहत्य कंसमोजसा विधातृशम्भुपूर्वकैः स्तुतः प्रसूनवर्षिभिर्मुमोदकेशवोऽधिकम् सदैव मोदरूपिणो मुदोक्तिरस्य लौकिकी यथोदयो रवेर्भवेत् सदोदितस्य लोकतः अनन्तचित्सुखार्णवः सदोदितैकरूपकः समस्तदोषवर्जितो हरिर्गुणात्मकः सदा इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये कंसवधो नाम त्रयोदशोऽध्यायः। श्रीमध्वेषार्पणमस्तु।